ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येम चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः
धीरः शनैश्चरस्येमां चकारस्तवमुत्तमां शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येद्बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमां
शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु
कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति ग्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगति खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति
घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगते खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन् मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु
स्कंधौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्क्षणेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु
शौरिर्मे हृदयं पातु नाभिं शनैश्चरोवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं शौरिर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां शौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन् मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदास्तौमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तौमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येम चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु
ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभःश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः
पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येम चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः
रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदास्तौमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां
सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येद्बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभःश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः
सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभःश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः
शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः
शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासा क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेश्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमम् शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभःश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः
कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठे नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमां चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभःश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः
स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः करता हरता पालयिता राज्यभुगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदास्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः
दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशी कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशी मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुगराज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदा स्तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद् विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्क्षणेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येम चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशो पातु शिखिकण्ठनिभश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजौ मे भयदोऽवतु शौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः सौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलाश छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावलीमुखः दीर्घो निर्मांसगात्रस्तु
शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुर्जटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः ग्रहराजः कराली च सूर्यपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः कृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सुर आत्मभूः विष्णुर्हरो गणपतिः कुमारः काम ईश्वरः कर्ता हर्ता पालयिता राज्यभुग्राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरः कर्मविधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदो रविनन्दनः ग्रहपीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर् महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिरुक्षदयिता त्रयोदशी तिथिप्रियः तिथ्यात्मा तिथिगणनो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः शमी पुष्पप्रियः श्यामस्त्रैलोक्याभयदायकः नीलवासः क्रियासिन्धुर् नीलाञ्जनचयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छायासुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यति ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यस्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु जगते सौरौ तदास्तौमिमं पठेत् पूजयेद्यः शनिं भक्त्या शमी पुष्पाक्षताम्बरेः विधाय लोहप्रतिमां नरो दुःखाद्विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद्विमुच्येत बद्धो मुच्येत् बन्धनात् रोगी रोगाद्विमुच्येत नरः स्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः नारद उवाच स्तवं निशम्य पार्थस्य प्रत्यक्षो भूत्शनेश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तरदधे तदा